नमः सर्वेभ्यः। लघुसिद्धान्तकौमुद्याः अस्मिन् वर्गे सर्वेषां स्वागतम्। येनाक्षरसमां नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। नमः सर्वेभ्यः। लघुसिद्धान्तकौमुद्याः संज्ञाप्रकरणस्य पूर्वार्धः अस्माभिः अधीयमानः अस्ति। तत्र आदौ माहेश्वरसूत्राणि ज्ञातवन्तः, सूत्रं नाम किं, तत्र प्रभेदाः किम् इति ज्ञातवन्तः। इत् संज्ञायाः विषये अपि गतवर्गे ज्ञातवन्तः। तत्र ग्रन्थमेव दृष्ट्वा किञ्चित् पुनरावर्तनं कृत्वा अग्रे गच्छामः। सर्वदा शास्त्रपाठः इति यदा भवति तत्र पङ्क्तिपाठः इति किञ्चित् विद्यते। इत्युक्ते पङ्क्तिशः अवगन्तव्यं। केवलम् एकम् अध्यायं पठित्वा, यथा इदानीं सामान्यतः भाषापाठः कुत्रचित् भवति चेत् तत्र पूर्णम् अध्यायं पठित्वा सारांशः ज्ञातव्यः इति भवति। तत् भिन्नं। काव्यं यदा पठामः तत्र आदौ विशिष्य प्राथमिकस्तरे यदा पठ्यते तत्र अस्तु अस्य तात्पर्यं किम् इति ज्ञायते, किन्तु शास्त्रे तथा न। एकैका अपि पङ्क्ति इस् अ सेण्टेन्स्। सो पङ्क्तिपाठः इत्युक्ते एकैकं वाक्यं स्वीकृत्य तस्य अवगमनार्थं तत् बोधनीयं गुरुणा, छात्रेण च पङ्क्तिशः अवगन्तव्यम्। तत्रापि पदशः अवगन्तव्यम् इत्यपि अस्ति। यतोहि अस्माकं शास्त्राणि सूत्राणि भिन्नं। सूत्रेषु तु अत्यन्तं काम्पाक्ट् भवति, किन्तु शास्त्रेषु अपि व्यर्थपदानि वा व्यर्थवाक्यानि वा न भवन्ति। एकं वाक्यं लिखन्ति चेदपि, एकम् उदाहरणं यच्छन्ति चेदपि तत्र कश्चित् विशेषः भवति। अतः मूलग्रन्थः यः अस्ति तं पङ्क्तिशः पठित्वा अवगमनं प्राप्तुं प्रयत्नः कर्तव्यः इत्यस्ति। प्रथमवारं यदा पठ्यते तदा एव सर्वम् अवगम्यते इत्यपि न वदामि। तत्र द्वित्रवारं यदा पठामः तदा मन्दं मन्दं तत्र अवगमनं भवति, किन्तु तत्र अवधानं भवेत्। ओ अस्तु, मया सर्वम् अवगन्तव्यम्। इदानीं लघुसिद्धान्तकौमुदी ग्रन्थः एवम् अस्ति चेत् तत्र सर्वाः पङ्क्तयः मया अवगन्तव्याः इति लक्ष्यं भवेत्। प्रथमवारमेव प्रायः तत् न शक्येत, किन्तु द्वित्रवारं यदा पठामः तदा शक्यते। अतः सर्वदा ग्रन्थः, पुस्तकं हस्ते अस्ति चेत् सः द्रष्टव्यः, अथवा यत्र ग्रन्थः उपलभ्यते ग्रन्थं दृष्ट्वा किम् अवगतं किं न अवगतम् इति चिन्तनीयम्। लघुसिद्धान्तकौमुद्याः प्रथमं प्रकरणमस्ति संज्ञाप्रकरणं। यथा मया उक्तं, प्राधान्येन प्रमुखाः संज्ञाः उच्यन्ते। अत्र अस्मिन् प्रकरणे विद्यमानानि सर्वाणि सूत्राणि संज्ञासूत्राणि न, अष्टाध्याय्याः सर्वाणि संज्ञासूत्राणि अपि अत्र न विद्यन्ते। प्रमुखाणां संज्ञानां विवरणम् अत्र दीयते। तत्र आदौ माहेश्वरसूत्राणि सन्ति। अ इ उण् ऋलृक् ए ओङ् ऐ औच् हयवरट् लण् ञमङणनं झभन्य घढधष् जबगडदश् खफछठथचटतव् कपै शशसर् हल् इति माहेश्वराणि सूत्राणि। एतावदेव मया पाठितमस्ति। अग्रे कानिचन वाक्यानि सन्ति, तानि वाक्यानि अद्य पाठयिष्यामि। अणादिसंज्ञार्थानि येषामन्त्याः इतः हकारादिषु अकारः उच्चारणार्थः लण् मध्ये तु इत्संज्ञकः इति यानि चत्वारि वाक्यानि सन्ति तानि न पाठितानि, अहम् अद्य पाठयिष्यामि। अग्रे गच्छामः। अग्रे अस्माभिः सूत्रत्रयं गतवर्गे अधीतम्।
किं किं ज्ञातवन्तः तत्र प्रथमं सूत्रमस्ति लघुसिद्धान्तकौमुद्यां हलन्त्यं हल् अन्त्यम् इति पदद्वयम् उपदेशे अन्त्यं हल् इत् स्यात् इति सूत्रार्थः इदं संज्ञासूत्रमस्ति उपदेशे अन्ते विद्यमानस्य व्यञ्जनवर्णस्य इत् इति संज्ञा दीयते अनेन सूत्रेण हलन्त्यम् इति संज्ञासूत्रम् इत् iti samjna. The actual name is it. The sutra which gives that name is halantyam. Upadeshaha adyocharanam. तत्र उपदेशे अन्त्यं हल् इति यदा उच्यते तत्र उपदेशः नाम कः आद्योच्चारणम् आद्यं प्रथमम् उच्चारणं पाणिनिः यदा प्रथमतः किमपि उपदिशति सः उपदेशः इत्युच्यते तत्र विशिष्य धातु सूत्र गण उणादि वाक्यलिङ्गानुशासनम् आगमप्रत्ययादेशाः उपदेशाः प्रकीर्तिताः इति काचित् प्राचीनकारिका दृष्टा तेषु सर्वेषु यत्र यत्र अन्ते हल् वर्णः विद्यते सः इत्संज्ञकः भवति इत्यर्थः तत्र केनचित् पृष्टम् अत्र हलन्त्यम् इत्यपि सूत्रं तत्र अन्ते मकारः हल् वर्णः अस्ति तस्यापि इत्संज्ञा भवति वा इति चेत् भवितुम् अर्हति मया गतवर्गे एतदपि उक्तं प्रयोजनं विना इत्संज्ञा न क्रियते इत्संज्ञा अत्र भवितुम् अर्हति किन्तु किमपि प्रयोजनं नास्ति अत्र मकारस्य इत्संज्ञां कृत्वा लोपं कुर्मः चेत् किमपि न सिद्ध्यति माहेश्वरसूत्रेषु अन्ते विद्यमानस्य वर्णस्य इत्संज्ञा क्रियते तेन प्रत्याहारनिर्माणम् इति प्रयोजनं सिद्ध्यति अत्र न सिद्ध्यति अतः सूत्रेषु माहेश्वरसूत्रेषु एव हलन्त्यम् इत्यस्य उपयोगं कुर्मः अन्यत्र सर्वत्र धातूनां आगमानां प्रत्ययानाम् आदेशानां सर्वत्रापि हलन्त्यम् इत्यस्य प्रसक्तिः भवति अन्यत् किमपि दृष्टम् अस्माभिः अनुवृत्तिः इति व्याकरणे बहु मुख्यः कश्चित् अंशः सूत्रेषु अदृष्टं पदं सूत्रान्तरात् अनुवर्तनीयं सर्वत्र पाणिनि व्याकरणे प्रत्येकं सूत्रं स्वयं पूर्णं न भवति तत्र पूर्वतनसूत्रात् किञ्चित् अनुवर्तते अल्पाक्षरत्वमेव अत्र कारणं तत्र सप्तसूत्राणि सन्ति चेत् सर्वत्र पुनः पुनः उपदेशे इत् इत्यादि वदामः चेत् तत्र गौरवं भवति इट् बिकम्स् बिग्गर् सो फार् कम्प्रेशन् पाणिनिना तत्र पुनः पुनः नोच्यते तत्र अनुवृत्तिः इति स्वीक्रियते बहुभिः तदपि पुनः पुनः पृष्टं कथं ज्ञायते अनुवृत्तिः इति अस्मिन् स्तरे प्रारम्भिकस्तरे तत्र सूत्रं दृष्ट्वा एव अस्माभिः ज्ञातव्यम् अहं वदामि एकैकं सूत्रं यदा पठामः तदा तत्र अस्माभिः ज्ञातव्यं पुस्तकेषु भवति अत्रापि आदौ अनुवृत्तिः इत्युक्त्वा किं किम् अनुवर्तते इति दीयते आदौ प्रारम्भस्तरे ततः एव ज्ञातव्यं यथा अग्रे पठामः तदा सामान्यतः अनुवृत्तिः ज्ञायते प्रकरणं पश्यामः चेत् किं किम् अनुवर्तते इति ज्ञायते किन्तु सर्वस्मिन्नपि काले कुत्रापि तत्र अनुवृत्तिविषये सन्देहः अस्ति चेत् ग्रन्थाधारेण एव पठनीयं भवति व्याख्यानं कौमुदी वा काशिका वा पश्यामः चेत् तत्र स्पष्टम् उच्यते द्वितीयं सूत्रम् अपि संज्ञासूत्रमासीत् अदर्शनं लोपः इति प्रसक्तस्य अदर्शनं लोपसंज्ञं स्यात् इति सूत्रस्य अर्थः लोपः इति संज्ञा कस्य अदर्शनं द प्रोसेस् ऑफ समथिंग डिसअपियरिंग इज कॉल्ड लोप इदमपि संज्ञासूत्रम् तृतीयं सूत्रमस्ति तस्य लोपः इति विधिसूत्रं तस्य इतः लोपः स्यात् इत् इति अनुवर्तते इत् संज्ञा यस्य यस्य भवति तस्य सर्वस्य अपि लोपः भवति इति अनेन सूत्रेण उच्यते एवञ्च किं कुर्मः माहेश्वरसूत्रेषु इ उण् ऋलक् इत्यत्र सर्वत्र अन्ते ण् क च इत्यादि ये वर्णाः सन्ति तेषां
हलन्त्यम् इति इत् संज्ञा भवति तस्य लोपः इत्यनेन तेषां लोपः भवति। तर्हि किमर्थं ते वर्णाः तत्र योजिताः इति चेत् णादयः अणाद्यर्थाः। नकारः ककारः इत्यादीनां वर्णानां प्रयोजनमस्ति अण् इत्यादि निर्माणम्। अण् इत्यादि किम् इति अद्यतनवर्गे वयं पश्यामः। अत्र द्वित्राः प्रश्नाः यदि अत्यन्तं प्रस्तुताः सन्ति तर्हि उत्तरं दास्यामि। अनुवृत्तिः अधिकारसूत्रात् एव भवति वा इति प्रश्नः नास्ति। सर्वेभ्यः सूत्रेभ्यः अनुवृत्तिः भवितुम् अर्हति। अधिकारसूत्रम् इति इट् इस् जस्ट् अ हेडिंग। सामान्यतः बहुषु सूत्रेषु एकस्य पदस्य योजनं करणीयं चेत् तत्र अधिकारः उपयुज्यते, किन्तु अन्यत्र सर्वेभ्यः सूत्रेभ्यः अनुवृत्तिः स्वीकर्तुं शक्यते, सर्वेषु सूत्रेषु स्वीकर्तुं शक्यते। कुत्र भवति, कस्य पदस्य भवति इत्यादि तु व्याख्यानाधारेण ज्ञातव्यम्। द्वितीयः प्रश्नः अस्ति, सर्वाणि अत्र वाक्यानि कण्ठस्थीकरणीयानि वा इति। कण्ठस्थीकरणीयम् इति नियमः नास्ति। मया आदौ मौखिकाभ्यासार्थं यन्निर्दिष्टमस्ति तस्य कण्ठस्थीकरणं निश्चयेन करणीयम्। मूलग्रन्थस्य कण्ठस्थीकरणं क्रियते चेत् लाभाय भवति निश्चयेन। विद्वांसः, महान्तः विद्वांसः ये सन्ति तेषां तु सर्वे एतादृशग्रन्थाः तत्र विशिष्य सूत्रार्थः इत्यादि कण्ठस्थं भवत्येव। यदि शक्नुवन्ति तत्र प्रयत्नं कर्तुम् अर्हन्ति, नो चेत् नास्ति। अग्रे गच्छामः। अद्यतनपाठः अस्ति प्रत्याहारः इति। इत् संज्ञा इति ज्ञातवन्तः। माहेश्वरसूत्रेषु इत् संज्ञायाः प्रयोजनं भवति प्रत्याहारनिर्माणम् इत्यपि ज्ञातवन्तः। कथं क्रियते प्रत्याहारः इति पश्यामः। तत्र सूत्रमस्ति आदिरन्त्येन सहेता इति। आदिः अन्त्येन सह इता इति पदानि सन्ति। अत्र प्रथमाध्यायस्य प्रथमपादे एकसप्ततितमम् इदं सूत्रम् आदिरन्त्येन सहेता इति। आदिः अन्त्येन सह इता इति पदच्छेदः। आदिः इति प्रथमाविभक्तौ एकवचने, अन्त्येन इति प्रथमाविभक्तौ क्षम्यतां तृतीयाविभक्तौ एकवचने। अत्र दोषः अस्ति। अन्त्येन इति तृतीयाविभक्तौ एकवचने। दिस् शुड् बि 3-1 instead of 1-3. सह इति अव्ययम्। इता इत्यपि तृतीयाविभक्तौ एकवचने एव। So I will just change it. कृपया टिप्पणी पुस्तकं स्वीकृतम् अस्ति चेत् तत्र परिवर्तयन्तु. If you have taken a printout, please change it. It is 3-1, not 1-3. तृतीया विभक्तिः एकवचनम् इत्यर्थः। आदिः अन्त्येन इता सह इति सूत्रम्। संज्ञासूत्रं भवति अन्त्येन इता सहितः आदिः। आदिः प्रथमः वर्णः। यः कश्चित् प्रथमः वर्णः अन्त्येन इता सहितः। इत् इत्यस्य तृतीया विभक्तिः इता, वित् एन् इत् लेटर् इत्यर्थः। इत् इतौ इतः, इतम् इतौ इतः, इता इति तृतीया विभक्तौ एकवचनम्। कीदृशः सः इत्? अन्त्यः। अन्त्येन इता सहितः। अन्त्येन इति इता इत्यस्य विशेषणम्। सो अन्त्येन इता सहितः आदिः। कश्चित् आदिवर्णः अन्त्येन इत् संज्ञकेन वर्णेन सह भवति चेत् इत्यर्थः। सूत्रे अन्यत् किमपि नास्ति, अनुवृत्तिः अपि न। किं भवति?
एकः आदिवर्णः अस्ति, अन्त्यवर्णः अस्ति, तर्हि कस्य संज्ञा भवति इति चेत् आदेः आरभ्य अन्त्यपर्यन्तं यद्यदस्ति तस्य संज्ञा भवति इति अध्याहारः क्रियते। यथा काव्येषु बहुत्र अध्याहारः क्रियते, दट् विच इज ऑब्वियस अथवा इम्प्लाइड इत्युच्यते, एवम् अत्रापि मध्यगानां स्वस्य च संज्ञा स्यात्। अन्त्येन इता सहितः आदिः संज्ञा भवति। कः अर्थः इति अग्रे एव ज्ञास्यते, चिन्ता मास्तु। अत्र दर्शयामि, पुनः आगच्छामः। अन्त्येन इता सहितः आदिः इत्युक्ते किम्? आदिः कः? अ इति आदिः, प्रथमः वर्णः, अ बिगिनिंग इत्यर्थः। प्रथमः इत्युक्ते माहेश्वरसूत्रेषु प्रथमः एव इति न, सो somewhere you begin, that is आदि। अन्त्यम् इत् कः अस्ति? नकारः। अ इ उ ण इत्यत्र नकारस्य हलन्त्यम् इत्यनेन इत्संज्ञा अस्ति। सो अन्त्येन इता सहितः आदिः किं भवति? अण् इति भवति। अन्त्येन इत्संज्ञकेन नकारेण सहितः आदिवर्णः नाम अकारः, अण् इति, अयमेव प्रत्याहारः। अण् इत्युक्ते किम् इति चेत् मध्यगानाम्, आदि अन्त्ययोः मध्ये यद्यदस्ति इ उ स्वस्य नाम आदेः अपि संज्ञा भवति। अर्थात् अण् is a name given to what? All letters starting from a till you reach न। सो अण् इति संज्ञा। अकारादारभ्य नकारपर्यन्तं ये ये वर्णाः सन्ति ते सर्वे वर्णाः अण् इत्यनेन उच्यन्ते। अतः अण् इत्युक्ते अ इ उ इत्यर्थः। एतदेव अनेन सूत्रेण उच्यते आदिरन्त्येन सहेता। पुनः पश्यामः तत्र वाक्यानि। अन्त्येन इता सहितः आदिः मध्यगानां, ये ये आदि अन्त्ययोः मध्ये विद्यन्ते तेषां वर्णानां स्वस्य च, आदिः स्वस्य नाम आदिवर्णस्य च संज्ञा स्यात्। यथा अण् इति अ इ उ वर्णानां संज्ञा। अनेन सूत्रेण अण् इति संज्ञा क्रियते। तया संज्ञया किं किं गृह्यते? अ इ उ एते वर्णाः गृह्यन्ते। एवम् अनेनैव प्रकारेण अन्ये अपि प्रत्याहाराः क्रियन्ते। अच् हल् अल् इत्यादयः, एते सर्वे अपि प्रत्याहाराः क्रियन्ते। प्रत्याहार निर्माणस्य सूत्रमस्ति आदिरन्त्येन सहेता। प्रत्याहारः इति शब्दः पाणिनिना न प्रयुक्तः। पाणिनिः प्रत्याहारः इति न कथयति, किन्तु व्यवहारे प्रसिद्धः अस्ति। महाभाष्ये अपि प्रत्याहारः इति व्यवहारः अस्ति। सर्वे वैयाकरणाः प्रत्याहारः इति वदन्त्येव। अतः वयं प्रत्याहारः इति स्वीकुर्मः। कः प्रत्याहारः? अण् इति प्रत्याहारः। अच् हल् अल् इत्यादयः प्रत्याहाराः सन्ति। इदं पुनः सम्यक् दृष्ट्वा अवगच्छन्तु। किमुच्यते सूत्रेण? अन्त्येन इता सहितः आदिः मध्यगानां स्वस्य च संज्ञा स्यात्। अण् इति संज्ञा अ इ उ वर्णानां भवति। सो अण् इति अत्र अस्ति। आदिः अकारः, मध्यगाः इ उ एते। तर्हि के प्रत्याहाराः सन्ति? कांश्चन बहु प्रसिद्धान् प्रत्याहारान् पश्यामः। अच् इत्यस्ति। अजन्तः इति वदामः। अच् सन्धिः इति। अच् इत्युक्ते स्वराः। कथम्? अकारादारभ्य चकारपर्यन्तम् अच् इति प्रत्याहारः। अ इ उ ऋ ए ओ ऐ औ इति वर्णाः गृह्यन्ते। हल्, हलन्त्यम् इत्यत्र दृष्टम्। हल् इत्युक्ते व्यञ्जनानि इति मया उक्तम्। कथम्? एवं ह य वरट् इत्यत्र हकारादारभ्य
हल् इत्यत्र लकारपर्यन्तं प्रत्याहारः अस्ति। यण् यण् सन्धिः। किमर्थं यण्? यवरल यकारादारभ्य णकारपर्यन्तं तत्र वर्णाः सन्ति। यवरल इति। ञम् इति प्रत्याहारः अस्ति। वर्गपञ्चमाः ञमाङाणानं सर्वत्र कर्तुं शक्यते। एवं झष् इति वदामः चेत् झभघढध वर्गचतुर्थाः। जश् जष्ट्वसन्धिः। किमर्थं? जश् इत्युक्ते वर्गतृतीयाः जबगडद। खै वर्गस्य द्वितीयवर्णाः प्रथमवर्णाः खफ छठथ चटत कप ख य खै। शल् श शल् इति ऊष्मवर्णाः। sh are called ushma varnas. Yavarala are called antasthaha. Shal sh are called ushmana. अन्यदपि अस्ति। हश् इत्यस्ति। ह इत्यारभ्य जबगडदश् हयवरल ञमगणन झभघढध जबगडद मृदुव्यञ्जनानि इति सामान्यतः उच्यन्ते। एवं खर् इति अस्ति। खफ छठथ चटत कप शोषस कर्कशव्यञ्जनानि। एतानि कानिचन एते केचन प्रसिद्धाः प्रत्याहाराः उदाहरणार्थम् अत्र प्रदर्शिताः सन्ति। अत्र केचन अंशाः ज्ञातव्याः। आदिः इत्युक्ते माहेश्वरसूत्रेषु यः कोऽपि वर्णः सः सूत्रस्य आदौ एव भवेत् इति नास्ति। अ इत्येव इति न। इ इत्यारभ्य अपि प्रत्याहारः कर्तुं शक्यते। उ इत्यारभ्य अपि प्रत्याहारः कर्तुं शक्यते। अन्त्यः कः भवेत्? आदेः अनन्तरं विद्यमानः यः कोऽपि इत्संज्ञकवर्णः। अत्र रिवर्स् अथवा बैक्वर्ड् नास्ति। अ इ उण् इति आरभ्य अग्रे एव गन्तव्यम्। अतः अहमिदानीं हयवरट् इत्यत्र हकारादारभ्य प्रत्याहारं कर्तुम् इच्छामि चेत् ततः अग्रे विद्यमानः एव इत्संज्ञकवर्णः स्वीकरणीयः। तत्र पूर्वं पृष्ठतः गत्वा अ इ उण् इत्यत्र यः णकारः अथवा ऋलक् इत्यत्र यः ककारः तेन सह हकारस्य प्रत्याहारः कर्तुं न शक्यते। अन्त्यः आदेः अनन्तरं विद्यमानः। अत्र अनन्तरम् इत्युक्ते आफ्टर्वर्ड्स् इत्यर्थः। द अन्त्य by the name itself, adi antya means beginning and end when you move in a sequence, and the sequence is always forward, it is not backward. So adi is somewhere beginning and then something comes afterwards is the antya. के वर्णाः तत्र गृह्यन्ते इति चेत् आदिवर्णः गृह्यते। मध्ये विद्यमानाः सर्वे इत् सम्यक भिन्नाः वर्णाः गृह्यन्ते। अर्थात् इदानीं खर् इति प्रत्याहारं स्वीकुर्मः। खफ छठथ चटत व इति कश्चित् वकारः अत्र अस्ति। सः इत् सम्यक वर्णः। हलन्त्यम् इत्यनेन इत् संज्ञा अस्ति। अतः खर् इति प्रत्याहारे यद्यपि सः वकारः मध्ये अस्ति, एषः कपै इत्यत्र यकारः मध्ये अस्ति, प्रत्याहारे तेषां ग्रहणं न भवति। मध्ये ये इत्संज्ञक भिन्नाः वर्णाः सन्ति ते एव वर्णाः प्रत्याहारेण गृह्यन्ते। अतः अच् इत्युक्ते अ इ उ एव, ण क ङ इत्यादीनाम् अच्त्वं नास्ति। अत्र वकारस्य यकारस्य वा खर् इति संज्ञा नास्ति। इत्सम्यकवर्णानां लोपः भवति। तत्र कारणानि सन्ति, बहुधा भाष्यादिषु चर्च्यन्ते। इदानीं तेषां चर्चा मास्तु, न भवति इत्येव ज्ञातव्यम्। सो ग्रहणं प्रत्याहारेण केषां वर्णानां ग्रहणं भवति? आदिवर्णस्य भवति। मध्ये विद्यमानानां
सर्वेषाम् इत्संज्ञक भिन्नानां वर्णानां ग्रहणं भवति। कति प्रत्याहाराः सन्ति तर्हि इति चेत् तत्र गणितशास्त्रे कॉम्बिनेशन इति उच्यते। इदानीं 14 इत्संज्ञकवर्णाः सन्ति। सो इफ यू गो ऑन काउंटिंग, इदानीम् आदौ णकारः अस्ति, तत्र अण् इण् उण् इति त्रयं कर्तुं शक्यते। एवम् अग्रे ऋलक् इत्यत्र ककारः अस्ति, अक् इक् उक् ऋक् लक् इति एवं गणना कर्तुं शक्यते। एवं गणनां कुर्मः चेत् तत्र 300 प्रत्याहाराः सम्भवन्ति। So you can theoretically create more than 300, किन्तु ते सर्वे प्रत्याहाराः नोपयुज्यन्ते। किमर्थम् इति चेत् प्रत्याहाराणां किं प्रयोजनं? समानधर्मवतां वर्णानां ग्रहणं। व्याकरणे कदाचित् यत्र वर्णस्य कार्यं भवति तेषां वर्णानां परस्परं कश्चित् सम्बन्धः भवति, तदा एव तेषां सर्वेषां वर्णानां समानरीत्या कार्यं भवति। So they are not random groups. The actual pratyaharas used in the Shastra are all groups of related letters which are related to each other in some way. अतः सर्वे प्रत्याहाराः व्याकरणे नोपयुज्यन्ते। कति उपयुज्यन्ते इति चेत् एवं 44 प्रत्याहाराः सन्ति। तत्र दीयन्ते, एवं ज्ञातव्यं नास्ति, यथा प्रथम णकारेण एकः एव प्रत्याहारः क्रियते, अण् इति। ऋलक् इत्यत्र ककारेण त्रयः प्रत्याहाराः क्रियन्ते, अक् इक् उक्। ङकारेण एक एव, एङ् इति। यद्यपि अङ् इति वक्तुं शक्यते, सः प्रत्याहारः कुत्रापि नोपयुक्तः। इङ् इति नोपयुक्तः, एङ् इत्येव पाणिनिना उपयुक्तमस्ति। एवम् एते सन्ति। सो सूत्रवार्तिककृद्भिः, सूत्रकारेण पाणिनिना वार्तिककारेण वा प्रयुक्ताः प्रत्याहाराः तत्रापि माहेश्वरसूत्राधारिताः। अन्यत्र अपि वस्तुतः प्रत्याहाराः क्वचित् सन्ति। यथा वयं सुप् इति वदामः, सुबन्तं, तिङन्तं, तत्र सुप् इति प्रत्याहारः, तिङ् इति प्रत्याहारः, किन्तु माहेश्वरसूत्रे नास्ति। तत्र अन्यत्र प्रत्ययानां गणना अस्ति, अग्रे वयं तत् जानीमः। माहेश्वरसूत्रम् आधृत्य 44 प्रत्याहाराः एव शास्त्रे उपयुक्ताः सन्ति। तत्रापि एकः प्रत्याहारः तत्र किं डिबेटेड इति वदन्ति, तस्य विषये चर्चा अस्ति। केचन वैयाकरणाः अङ्गीकुर्वन्ति, केचन नाङ्गीकुर्वन्ति। इदानीं तत्र अस्माभिः तद्विषये इदानीं चिन्तनीयं नास्ति। एते प्रत्याहाराः सन्ति। So there are 43 here. The one additional thing is called ra pratyahara. We will see about it later in the Laghu Siddhanta Kaumudi. Okay. So ete eva pratyaharaः सन्ति। तत्र पश्यन्ति चेत् प्रत्याहारावली इत्येव दत्तमस्ति, यत्र सर्वे प्रत्याहाराः तैः प्रत्याहारैः के वर्णाः गृह्यन्ते, कस्मिन् सूत्रे प्रत्याहारस्य उपयोगः क्रियते। केवलं प्रत्याहारं कृत्वा किमपि प्रयोजनं नास्ति। प्रत्याहारस्य उपयोगः सूत्रे वा वार्तिके वा कर्तव्यम्। तत्र एकम् उदाहरणं दत्तमस्ति। एकत्र एव भवति इति न, तत्र अक् इत्युक्ते अ इ उ ऋ ल इति पञ्चवर्णाः, अकस्सवर्णे दीर्घः इति सवर्ण दीर्घ संधि विधायकं सूत्रं, तत्र अक् इत्यस्य उपयोगः कृतः अस्ति इति अत्र सर्वं द्रष्टुं शक्यते। Right? So this is just for reference. Please remember, प्रत्याहारः अत्र दृष्ट्वा न करणीयः। प्रत्याहारः मनसि नास्ति चेत् व्याकरणे किमपि कर्तुं न शक्नुमः। अतः एतावता यदि मौखिकाभ्यासः सम्यक् कृतः अस्ति तर्हि माहेश्वरसूत्राणि कण्ठस्थानि भवेयुः। माहेश्वरसूत्राणि कण्ठे सन्ति चेत् प्रत्याहारः निश्चयेन वक्तुं शक्यन्त एव।
तत्र स्वयम् अभ्यासः कर्तव्यः, स्वयम् अस्माभिः प्रत्याहाराणां विषये ज्ञानं सम्पादनीयम्. It is one of the most fundamental things of व्याकरण. This is for reference. कदाचित् सन्देहः भवति चेत् तत्र गत्वा द्रष्टुं शक्यते. अत्र अण् इति प्रत्याहारद्वयं दृश्यते. Right? नकारः द्विवारम् अस्ति किल? अ इ उण् इत्यत्र एकत्र अस्ति, पुनः लण् इत्यत्र अस्ति. अण् प्रत्याहारः उभयथापि कर्तुं शक्यते. वस्तुतः पाणिनिना 99% अस्यैव उपयोगः कृतः अस्ति. अर्थात् अ इ उ इत्येव. अण् इत्युक्ते प्रायः सर्वेषु सूत्रेषु अ इ उ इत्येव एकमेव सूत्रमस्ति, अणुदित्सवर्णस्य च प्रत्ययः इति. एकस्मिन् एव सूत्रे द्वितीयणकारपर्यन्तम् अणः प्रयोगः कृतः अस्ति. तत्र कथं ज्ञायते इति पुनः पुनः न पृच्छन्तु. अहं यत्किमपि वदामि चेत् इदानीं भवन्तः कथं ज्ञायन्ते इति पृच्छन्ति चेत् मम एकमेव उत्तरं, ग्रन्थेभ्यः ज्ञायते. तेषां पठनं करणीयं. ग्रन्थेभ्यः इत्युक्ते तैः उक्तम् इत्यतः इति न, तत्र युक्तिपूर्वकमेव कथितम् अस्ति. सा युक्तिः इदानीमेव अस्माभिः ज्ञातुं न शक्यते इत्येव तात्पर्यं. बहूनाम् एतादृशानां विषयाणां ज्ञानं प्रौढस्तरे प्राप्नुमः. इदानीं किं ज्ञातव्यम्? अण् इत्युक्ते सामान्यतः अ इ उ इत्येव केवलम् एकस्मिन् सूत्रे. अणुदित्सवर्णस्य च प्रत्ययः इति तदपि सूत्रम् अत्रैव संज्ञाप्रकरणे अस्ति. एकस्मिन् एव सूत्रे अण् इत्युक्ते अ इ उ ऋ ल ए ओ ऐ औ ह य व र ल पर्यन्तं भवति. तद्विहाय अन्यत्र सर्वत्रापि अण् इत्युक्ते अ इ उ इत्येव. इण् इति तु सर्वदा द्वितीयणकारपर्यन्तम् एव. कदापि इण् इत्युक्ते केवलम् इ उ इति न भवति. इण् प्रत्याहारः पाणिनिना सर्वदापि द्वितीयणकारेण सह एव उपयुक्तः अस्ति. इण् इत्युक्ते सर्वदापि अकारं विहाय अन्ये स्वराः ह य व र ल इति सर्वेपि भवन्ति. एतद्वयमपि इदानीं ज्ञातव्यं. तस्य विचारे अग्रे ज्ञायते. तत्र नीलवर्णे यत् प्रत्याहारद्वयम् अस्ति तद्वयमपि केवलं वार्तिककारेण प्रयुक्तमस्ति. सो पाणिनिना ञम् इति वा चै इति वा न प्रयुक्तं, वार्तिककारेण प्रयुक्तमस्ति. अन्ये सर्वे प्रत्याहाराः सूत्रे वार्तिके सर्वत्रापि दृश्यन्ते. Astu, I'll just take a small break here and see if there are प्रत्याहारः इत्युक्ते किम्? एतेषां सर्वेषां प्रत्याहारः इति नाम. प्रत्याह्रियन्ते संक्षिप्यन्ते वर्णाः अनेन इति प्रत्याहारः. प्रत्याहार literally means abbreviation for letters. So अण् अक् इक् उक् इत्यादीनां प्रत्याहारः इति व्यवहारः अस्ति. अयं प्रत्याहारः भिन्नः. योगस्य अष्टाङ्गेषु अष्टसङ्गेषु अपि अस्ति. आसन प्राणायाम प्रत्याहार इति सः सर्वथा भिन्नः. व्याकरणशास्त्रस्य प्रत्याहारस्य अयमर्थः.
व्यञ्जनानां यल् इति प्रत्याहारः भवितुमर्हति वा कथञ्चित् हकारः द्विवारमस्ति इति भवितुमर्हति, पाणिनिना तु तथा न प्रयुक्तमस्ति, हल् इत्येव प्रयुक्तमस्ति। तत्र स्वस्य इत्यस्य पदस्य का आवश्यकता? अन्त्येन इता सहितः आदिः मध्यगानां स्वस्य च संज्ञा स्यात् इति उच्यते। तत्र स्वस्य इति किमर्थम् इति चेत् कदाचित् भ्रमः भवेत्, अन्तिमवर्णः इत्वर्णः कथञ्चित् न गृह्यते, एवम् आदिवर्णः अपि न गृह्यते, केवलं मध्ये स्थिताः वर्णाः एव गृह्यन्ते इति भ्रमः स्यात्. So since we are not taking the ending letter, it's an it samnya letter, you can also leave out the adi. You can just say whatever comes in between will be taken. तथा न आदिवर्णस्य ग्रहणम् अस्ति इति बोधयितुं तत्र विशिष्य स्वस्य च संज्ञा स्यात् इत्युच्यते। प्रत्याहारावलिः सिद्धान्तकौमुद्याम् अस्ति वा इति चेत् नास्ति, बहुत्र ग्रन्थेषु दृश्यते, काशिकायाम् अस्ति। अण् इति संज्ञा, तेन गृहीताः वर्णाः संज्ञिनः, संज्ञा संज्ञी इत्यस्ति, अग्रे अपि वक्ष्यामि। संज्ञा means a name, so that which is labeled by that name is called samgni. यथा it iti samgnya, antyam hal samgni, that which is designated by the samgnya is called samgni. Okay, so tatra kadachit किम 42 द्वाविंशतिः प्रत्याहाराः इति यदा उच्यते तत्र एकः प्रत्याहारः उणादिसूत्रेषु अस्ति। उणादिसूत्राणि पाणिनिना कृतानि वा न वा इति सन्देहः अस्ति, अतः कदाचित् प्रत्याहारगणनायां 240 इत्युच्यते। तत्र +1 इति द्विवारं लिखित्वा आस्टरिस्क् स्थापनीयं भवति। अत्र र इति एकः, यत्र 42 अस्ति तत्र र इति एकः प्रत्याहारः, अपरः न्यम् इति मन्ये, न्यमन्ताड्डः इति उणादिसूत्रे अस्ति। उणादिसूत्राणि पाणिनिना रचितानि वा न वा इत्यत्र पक्षभेदः अस्ति। तदा न्यम् इत्यपि निष्कास्य 240 इति गणनां कुर्वन्ति। पुस्तके 240 इत्यस्ति चेत्, so it is this table minus the nyam. So nyam इत्येतद् विहाय 42, एतदपि योजयित्वा 43। अपरः रप्रत्याहारः अत्यन्तं विशिष्टः प्रत्याहारः अस्ति, तस्यापि गणनां कुर्मः चेत् 44 इति भवति। Please elaborate on the rapratyahara. Definitely not. Rapratyahara has a whole monograph on it, written as Rapratyahara Khandanam, and there is another monograph on it saying Rapratyahara Khandanam. So it is definitely out of scope for elaboration at this level. We will learn about Rapratyahara when we come to Adgunaha and Uranraparaha. Tat kim iti janimah, तस्य विषये बहु ज्ञातव्यमस्ति, तत्सर्वम् अग्रे भवति। इदं सूत्रं विधिसूत्रं वा संज्ञासूत्रं वा इति चेत् संज्ञासूत्रमेव। अनेन सूत्रेण किमपि कार्यं न क्रियते। अ इ उ इत्येतेषां वर्णानाम् अण् इति संज्ञा दीयते। इट इज ओनली अप्लाइंग अ लेबल, इट इज नॉट मॉडिफाइंग एनीथिंग। अतः इदं संज्ञासूत्रमेव, विधिसूत्रं न। अत्र पुनः पुनः वदामि, अत्र बहवः कथम् इति प्रश्नाः सन्ति। कथं ज्ञायते इति प्रश्नः अस्मिन् स्तरे मास्तु। कथं ज्ञायते इति अग्रे जानीमः। यद् उच्यते तस्य ज्ञाने, किमर्थम् अण् इत्युक्ते एवं
इति चेत् तस्य ज्ञानम् अग्रे भवति। इदानीम् एवम् अस्ति इति जानीमः चेत् अलम्। ओके, चै इत्युक्ते किम्? च ट त क प वर्गप्रथमाः चै इत्यनेन उच्यन्ते। इदानीं किं कुर्मः? मया उक्तं तत्र माहेश्वरसूत्रानन्तरं लघुकौमुद्यां 4 वाक्यानि सन्ति। तत् मया पूर्वं न उक्तम्, इदानीं वक्ष्यामि। तत्र किमुच्यते? अ इ उण ऋ ल क ए ओङ् ऐ औच् शशसर् हल् इति माहेश्वराणि सूत्राणि अणादिसंज्ञार्थानि। इति अ इ उण् इत्यारभ्य हल् पर्यन्तं यानि उक्तानि तानि माहेश्वराणि सूत्राणि। किमर्थम् एतानि सूत्राणि सन्ति? अण् आदि संज्ञार्थानि। अयम् अत्यन्तं विशिष्टः क्रमः। तस्य किं प्रयोजनम् इति चेत् प्रत्याहारनिर्माणम् एव प्रयोजनम्। प्रत्याहारनिर्माणं किमर्थं? लाघवसिद्ध्यर्थम्। तत्र यत्र यत्र मया वर्णाः वक्तव्याः, यथा जष्ट्वसन्धिः अस्ति, तत्र मया किं वक्तव्यं? सामान्यतः वयम् एकं नियमं वदामः चेत् किं वदामः? अथवा यण् सन्धिमेव स्वीकुर्मः। तत्र किम् उच्यते अस्माभिः? इकारः ह्रस्वः अथवा दीर्घ इकारः, तस्मादनन्तरम् असवर्णः स्वरः अस्ति चेत् इकारस्य स्थाने यकारः आदेशः भवति। उकारः ऊकारो वा अस्ति, तदनन्तरम् असवर्णः स्वरः अस्ति चेत् उकारस्य स्थाने वकारः आदेशः भवति। ऋकारः ऋकारो वा अस्ति चेत् असवर्णस्वरे परे रेफः आदेशः भवति। लकारः अस्ति, तस्मात् परम् असवर्णः स्वरः अस्ति चेत् लकारः आदेशः भवति। एतावत् सर्वमपि वक्तव्यम् अस्माभिः। अयमेव यण्सन्धेः नियमः। किन्तु सूत्रकारेण किमुच्यते? इको यणचि, इकः यण् अचि, त्रीणि अपि पदानि प्रत्याहाररूपेण प्रयुक्तानि। इक् इत्युक्ते इ उ ऋ ल, यण् इत्युक्ते य व र ल, इक् इत्यस्य स्थाने य व र ल इति आदेशः भवति। कदा भवति? अचि, अच् इत्युक्ते स्वरः, स्वरे परे भवति। एवं तावान् दीर्घः नियमः अत्यन्तं लघुना रूपेण पाणिनिना उक्तः अस्ति। कथं संभवति इति चेत् प्रत्याहारद्वारा एव संभवति। यदि सः प्रत्याहारस्य उपयोगं न करोति, सर्वत्रापि पुनः पुनः सर्वेषां वर्णानाम् आवलिः वक्तव्या। तत्र तस्य वचने अपि क्लेशः भवति, अस्माकम् अवगमने अपि क्लेशः भवति। जश् इत्युक्ते, जष्ट्वम् इत्युक्ते किं? जबगडद इत्येते वर्णाः आदेशाः। प्रत्याहारः ज्ञायते चेत् सः कः सन्धिः इति झटिति ज्ञातुं शक्यते। तत्र अन्यः नियमः दीर्घरूपेण उच्यते चेत् वचने अपि क्लेशः, अवगमने अपि क्लेशः। अत एव अयं विशिष्टः क्रमः, माहेश्वरसूत्राणां क्रमः व्याकरणस्य आधारत्वेन स्वीकृतः अस्ति। अणादिसंज्ञार्थानि माहेश्वराणि सूत्राणि। So the Maheshwara Sutranam kim prayojanam? An adi, an ityadi, an etc. samgnya. Tesham tasam samgyanam nirmanam eva Maheshwara Sutranam kramasya prayojanam. Kevalam varnasya jnanam a I u ityadi matraka pathena api jnayate. किन्तु तत्र प्रत्याहारः कर्तुं न शक्यते। तदर्थम् एव माहेश्वरसूत्राणि स्वीकृतानि सन्ति। एषाम् अन्त्याः इतः, एषां नाम माहेश्वरसूत्राणाम् अन्त्याः अन्तिमवर्णाः इतः, इत् इतौ इतः इति बहुवचनं। मरुत् शब्दवत् इत् शब्दः माहेश्वरसूत्रेषु अन्तिमवर्णाः इत् संज्ञकाः सन्ति। कथं? हलन्त्यम् इति सूत्रेण। तत्र बहुभिः लिङ्गविषये पृष्टमस्ति। इत् इतौ इतः इत्यादि शब्दाः पुल्लिङ्गे एव प्रयुज्यन्ते, मरुत् शब्दवद् रूपाणि भवन्ति। अनन्तरम् अपरः अंशः उच्यते
हकारादिषु अकारः उच्चारणार्थः। कुत्र हकारादिषु? हयवरट्, लण्, न्यमगणनम् इत्यत्र सर्वत्रापि आकारः अस्ति। अत्र कदाचित् केनचित् पृष्टम् अयम् अत्यन्तं मुख्यः अंशः अस्ति। ह इति अहं यदा वदामि अत्र वर्णद्वयम् अस्ति। एकः हकारः व्यञ्जनवर्णः अस्ति, अपरः अकारः स्वरवर्णः अस्ति। ह अ इत्येव ह इति भवति। ह इति एकः वर्णः न, ह इत्यत्र हकारः अस्ति, अकारः अस्ति। इदानीं ह य व र एवं य इत्युक्ते तत्रापि य इति व्यञ्जनवर्णः अस्ति, अ इति स्वरवर्णः अस्ति। तर्हि अत्र सर्वत्रापि अकारः किमर्थः अस्ति इति चेत् उच्चारणार्थः, उच्चारणसौलभ्यार्थं। ह य व ऋ इति केवलं व्यञ्जनवर्णानि उच्यन्ते चेत् उच्चारणं नैव शक्यते। तत्र स्वयं राजन्ते इति स्वराः, अन्वग् भवति इति व्यञ्जनम्। व्यञ्जनस्य उच्चारणार्थं यद्यपि अण् इत्युक्ते स्वरानन्तरं व्यञ्जनस्य उच्चारणं कर्तुं शक्यते, स्वरात् पूर्वं शक्यते, किन्तु स्वरस्य साहाय्यं विना बहूनां व्यञ्जनवर्णानाम् उच्चारणं न शक्यते। तदर्थम् अत्र सर्वत्रापि अकारः उच्चारणार्थः अस्ति, सः न परिगणनीयः। अत एव हल् इत्युक्ते अत्र पश्यन्ति चेत् झष् इत्युक्ते अत्र केवलं व्यञ्जनवर्णाः एव भवन्ति, झ इति न। झष् इत्युक्ते झ भ घ ढ ध। तत्र माहेश्वरसूत्रेषु यद्यपि अकारः अस्ति, सः केवलम् उच्चारणार्थः अस्ति। झष् प्रत्याहारे अकारः नास्ति, केवलं व्यञ्जनवर्णाः एव तत्र सन्ति। तदेव वरदराजेन उच्यते हकारादिषु, सिद्धान्तकौमुद्याः एव पङ्क्तिः, हकारादिषु अकारः उच्चारणार्थः। ह य व र न्यामाङण झ भ घ ढ ध इति सर्वेषु व्यञ्जनेषु अकारः प्रत्याहारे न परिगणनीयः, केवलम् उच्चारणार्थः अस्ति इत्युक्त्वा अपरमेकां पङ्क्तिं वदति। लण् मध्ये तु इत् संज्ञकः। तत्र लण् इति एकं सूत्रमस्ति, षष्ठं माहेश्वरसूत्रं। ह य व रट् लण्। अत्र किमस्ति? ल अस्ति, अ अस्ति, ण अस्ति। त्रयः वर्णाः सन्ति। अत्र यः अकारः अस्ति सः विशिष्टः, सः उच्चारणार्थः अकारः न। उच्चारणार्थः अकारः इत्युक्ते किं? केवलम् उच्चारणमेव प्रयोजनम्, अन्यत् किमपि प्रयोजनं नास्ति इति। किन्तु लण् मध्ये तु इत् संज्ञकः। लण् इति सूत्रे यः अकारः अस्ति तस्य इत् इति संज्ञा अस्ति। केन सूत्रेण अस्माभिः इदानीमपि एतावता तत् सूत्रं नाधीतम्। उपदेशे अजनुनासिक इति एकं सूत्रमस्ति, तेन सूत्रेण अस्य इत् संज्ञा भवति। इत् संज्ञा यत्र भवति तत्र विशिष्टं प्रयोजनं भवत्येव। अत्र अकारस्य इत् संज्ञायाः प्रयोजनमस्ति र प्रत्याहार निर्माणम्। अधुना एव उक्तं मया, र इति कश्चित् प्रत्याहारः अस्ति, तस्य निर्माणार्थम् अयम् अकारः इत्संज्ञकः इति स्वीक्रियते। एतावदेव इदानीम् उच्यते। अग्रे यदा वयं र प्रत्याहारस्य अध्ययनं कुर्मः तदा स्वराणाम् इत्संज्ञा कथं भवति, तत्र लण् मध्ये अकारस्य इत्संज्ञायाः किं प्रयोजनम् इति इदानीं पार्क् कुर्वन्तु। अग्रे बहु शीघ्रमेव जानीमः। गुणसन्धिं यदा पठामः तदा अयं विषयः विस्तरेण उच्यते। तत्पर्यन्तं
तत्र पार्श्वे भवतु मस्तिष्के अस्ति एवं कश्चित् विशेषः अस्ति। किम् इत्यपि स्मर्तव्यं नास्ति। लण् इत्यत्र कश्चित् विशेषः अस्ति। कः विशेषः इति अग्रे ज्ञास्यते। तर्हि अद्य किं किं ज्ञातम् इति जानीमः। प्रत्याहारनिर्माणं केन सूत्रेण क्रियते? तत्र किं सूत्रम्? आदिरन्त्येन सहेता इति सूत्रमस्ति। अस्य कः अर्थः सूत्रस्य? अन्त्येन इत्संज्ञकवर्णेन सहितः आदिवर्णः प्रत्याहारः इति उच्यते. So there is a small typo here. Iti uchyate. So what is a pratyahara? Any letter of the Maheshwara Sutra, when it is joined with an it samnya letter, it forms a two-letter abbreviation like an, al, ak, etc. This is called a pratyahara. Pratyaharena adivarnādarabhya itsamyakavarnaparyantam madhye vidyamanaha sarve varnaha grihyante. So any pratyahara is an abbreviation starting from the first letter till you reach the last letter of the pratyahara, of course without counting any itsamnya letters in between. Udaharanartham an iti pratyaharaha. An ityukte kim? A, I, U iti trayah varnaha. प्रत्याहारेषु इत्संज्ञकवर्णानां ग्रहणं भवति वा न भवति. अतः अच् इत्युक्ते अ इ उण् इति न लेखनीयम्. अ इ उ ऋ ए ओ ऐ औ इत्येव लेखनीयम्. अवगतमिति मन्ये. अद्यतन अभ्यासं कुर्मः. अत्र प्रथमः अभ्यासः अस्ति सूत्रेषु प्रत्याहारः कः, के वर्णाः इत्युक्ते अत्र सूत्रं प्रश्नरूपेण सूत्रं दीयते. अस्मिन् सूत्रे कः प्रत्याहारः अस्ति, तेन प्रत्याहारेण के वर्णाः गृह्यन्ते इति वक्तव्यं. कथमेतद् ज्ञातव्यम् इत्यपि वदामि. तत्र वृद्धिरादैच् इति यदि प्रश्नः अस्ति, तत्र सूत्रपाठं प्रति गत्वा तत्र वृद्धि सूत्रसंख्या न ज्ञायते चेदपि चिन्ता नास्ति. यद्यपि इदं प्रथमं सूत्रं, सामान्यतः वदामि वृद्धि इति टैप् कुर्वन्ति चेत् आङ्ग्लभाषया अपि कर्तुं शक्यते, संस्कृतेन अपि कर्तुं शक्यते, उभयथा अपि लभ्यते. So it will give a few results. So you can see Vruddhiradeich. So just click on Vruddhiradeich. तत्र अन्तः किमस्ति? सूत्रच्छेदः. सूत्रे किं किं पदमस्ति इति पृथक् कृत्य दीयते. वृद्धिः, आत्, ऐच्. एतत् पश्यन्ति चेत् ओ अत्र ऐच् इति प्रत्याहारः अस्ति इति ज्ञायते. अहमेव एकं प्रदर्शयामि. एवं च वृद्धिरादैच् इत्यत्र कः प्रत्याहारः? ऐच् इति प्रत्याहारः. के वर्णाः? ऐ औ इति वर्णद्वयमेव अस्ति. ऐ औच् इत्येव सूत्रम्. अतः ऐच् इति प्रत्याहारेण ऐ औ इति वर्णद्वयं गृह्यते. उत्तररूपेण किं लेखनीयं? प्रत्याहारः लेखनीयः. प्रत्याहारे के वर्णाः भवन्ति इत्यपि लेखनीयम्. एकस्मिन् सूत्रे एकः एव प्रत्याहारः भवति इति नास्ति. अत्र पश्यन्ति चेत् द्वितीयं पश्यामः. एच इघ्रस्वादेशे इति सूत्रम्. तत्र गत्वा एच इति स्थापयन्ति चेत् सूत्रम् अत्र अस्ति. एच इघ्रस्वादेशे. एचः इक् ह्रस्व आदेशे इति पदत्रयम् अस्ति. तत्रापि एचः इति षष्ठी एकवचने अस्ति. एच् इत्यस्य षष्ठी विभक्तौ एकवचने एचः. तत्रापि पुनः सन्देहः अस्ति चेत् एचः इति प्रत्याहारः वा न वा इति. अग्रे गत्वा तत्र सूत्रार्थः इति पश्यन्ति चेत् तत्र स्पष्टं दत्तं भवति. एच् वर्णस्य इक् वर्णः. अर्थात् अत्र प्रत्याहारद्वयमस्ति. एच् इति एकः प्रत्याहारः, इक् इति अपरः प्रत्याहारः. तर्हि तेन किं गृह्यते
केऽपि वदन्ति वा? प्रयत्नं कुर्मः। वरुण वर्मा, please unmute yourself. नमो नमः। हा, श्रूयते? एच् श्रूयते, वदतु। प्रश्नः अस्ति? अत्र प्रत्याहारद्वयमस्ति। एच् इति एकः प्रत्याहारः, इक् इति अपरः प्रत्याहारः। एच् इत्युक्ते किं? के वर्णाः? एच् इति अस्मिन् प्रत्याहारे ए औ इति किं सूत्रम्? इक् ए औच् ए औच्। आरम्भतः माहेश्वरसूत्रं वदतु। ए ओङ् ऐ औच्, ए ओ ऐ औ। उत्तमम्। ए ओङ् ऐ औच् इति सूत्रद्वयं प्रत्याहृत्य ए ओ ऐ औ इति चत्वारः वर्णाः सन्ति। इक् इत्युक्ते किम्? चत्वारः वर्णाः। इक् इति अस्मिन् प्रत्याहारे अपि चत्वारः वर्णाः सन्ति। पञ्च वर्णाः सन्ति। अ इ उण् रिलिक्। अ अस्ति वा? अ इ उण् अ नास्ति। चत्वारः वर्णाः। इ उ रिलि। इ उ ऋ लृ इति चत्वारः वर्णाः सन्ति। एवम् एच् इत्युक्ते ए ओ ऐ औ, इक् इत्युक्ते इ उ ऋ लृ। इ उण् इ उण् इत्यत्र अकारः त्यक्तव्यः। इ इत्येव आदिवर्णः। इ उ ऋलृक्, सो ऋ लृ इति वर्णाः। अग्रिममस्ति इकोझल् इति। रमा गुरुराजन् भगिनी। नमस्ते भगिनी। हा, इक इत्युक्ते इ उ ऋ लृ। सम्यक्। झल् इत्युक्ते झ भ घ ढ ध, जप घ ढ ख फ छ ठ थ छ ठ थ क प श ष स ह। सम्यक्। सो इकः झल् इत्यत्रापि प्रत्याहारद्वयमस्ति। इक् इति प्रत्याहारः इ उ ऋ लृ पूर्वमपि दृष्टम्। झल् इति तु झभञ् इत्यारभ्य अन्ते हल् पर्यन्तं सर्वे वर्णाः सन्ति। झभघढध जबगडद खफछठत जटत कप श ष स ह एते वर्णाः। अवगतः अयम् अभ्यासः? सूत्रे कः प्रत्याहारः अस्ति इति ज्ञात्वा तत्र तेन प्रत्याहारेण के वर्णाः गृह्यन्ते इति ज्ञातव्यम्। अग्रिमः द्वितीयः अभ्यासः अस्ति वर्णानां संग्रहार्थं प्रत्याहारं लिखत इत्युक्ते अत्र अ इ उ ऋ लृ इति वर्णाः दीयन्ते। एते वर्णाः एतान् वर्णान् वक्तुं कः प्रत्याहारः उपयोक्तव्यः? What is the pratyahara that we can use to abbreviate these letters? Only these letters. I don't want a list of all the pratyaharas in which these letters are there. I want a pratyahara which can be used to represent only these 5 letters. Nothing more, nothing less. So which is the one pratyahara which can represent these 5 letters? Okay, सः प्रश्नः ये वक्तुम् इच्छन्ति। प्रसन्न वि। प्रसन्ना न श्रूयते। रूपसुधा वदतु।
अण् प्रत्याहारः अण् इत्यत्र किं भवति? अ इ अ उ इ इत्येव उन् भवति। ऋ अ लृक् इ अण् इत्येव। ऋ लृ अण् अल सारी ऋ लृक् अक् अक् सम्यक्। अक् केवलम् एतद् वक्तव्यम् अ इ उण् ऋ लृक्। ऋलृक् सो अ इत्यारभ्य क पर्यन्तम्। अतः अक् इति प्रत्याहारः अस्ति चेत् अ इ उ ऋ लृ एते वर्णाः भवन्ति। धन्यवादाः। अग्रिमं महालक्ष्मी भगिनी। नमस्ते भगिनी। श ऊष्मवर्णाः ह श श स ह सम्यक्। धन्यवादः। कः प्रत्याहारः? शल् शल् शशसर् हल्। अतः शल् इति प्रत्याहारेण ऊष्मवर्णाः गृह्यन्ते। सम्यक्। श्रीकण्ठन् महोदय। वर्गाणां तृतीयवर्णाः तेषां कृते कः प्रत्याहारः इति वक्तव्यम्। यू हैव टू अनम्यूट योरसेल्फ। जस् जस् प्रत्याहारः। जश् इति प्रत्याहारः। सूत्रं किम्? जबगडदश्। जबगडदश् सम्यक्। अतः जश् इति प्रत्याहारेण वर्गाणां तृतीयवर्णाः गृह्यन्ते। एवमेव अस्ति गृहकार्ये। प्रथमः अभ्यासः अत्र के प्रत्याहाराः के वर्णाः इति। द्वितीयः अभ्यासः एतेषां वर्णानां ग्रहणार्थं प्रत्याहारः कः इति वक्तव्यम्। अस्तु, धन्यवादाः। अद्य अत्र समापयामः वर्गम्। भानुवासरे अभ्यासस्य चर्चा भविष्यति। कृपया सर्वे भागं वहन्तु। कृपया अभ्यासं कुर्वन्तु विलिख्य, तदा एव अग्रे गन्तुं शक्नुमः। यदि प्रत्याहाराणां ज्ञानं नास्ति तर्हि अग्रे सन्धिषु किमपि ज्ञातुं न शक्यते। So you should be very comfortable with pratyaharas by the time we enter sandhis. Okay. येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्।